प्रियमित्राणि नमस्कारः। अष्टमीकक्ष्यायाः रुचिरा इति संस्कृतपाठ्यपुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। अद्य वयं चतुर्दशपाठस्य प्रथमं भागं पठिष्यामः। पाठस्य नाम अस्ति आर्यभटः इति। अधुना पाठपरिचयं पश्यामः। भारतवर्षे ज्ञानविज्ञानस्य प्राचीना परम्परा अस्ति। भारतीयविद्वज्जनैः एषा परम्परा इतोपि समृद्धा कृता। आर्यभटः भारतीयविद्वत्सु अग्रगण्यः अस्ति। दशांशपद्धत्याः प्रवर्तकरूपेण आर्यभटः विख्यातः। अनेन गणितशास्त्रस्य कृते नूतनः मार्गः दर्शितः। सः गणितस्य आधारेण आकाशस्थानां तारकाणां गतिविषयेऽपि सिद्धान्तान् दर्शितवान्। तस्य विद्वत्तायाः विवरणम् अस्मिन् पाठे दत्तम्। अधुना पाठस्य वाचनं कुर्मः। पूर्वदिशायाम् उदेति सूर्यः, पश्चिमदिशायां च अस्तं गच्छति इति दृश्यते हि लोके। परं न अनेन अवबोध्यमस्ति यत् सूर्यो गतिशीला इति। सूर्योचलः, पृथिवी च चला, या स्वकीये अक्षे घूर्णति इति साम्प्रतं सुस्थापितः सिद्धान्तः। सिद्धान्तोऽयं प्राथम्येन येन प्रवर्तितः स आसीत् महान् गणितज्ञः ज्योतिर्विच्च आर्यभटः। पृथिवी स्थिरा वर्तते इति परम्परया प्रचलिता रूढिः तेन प्रत्यादिष्टा। तेन उदाहृतं यद् गतिशीलायां नौकायाम् उपविष्टः मानवः नौकां स्थिरामनुभवति, अन्याञ्च पदार्थान् गतिशीलान् अवगच्छति। एवमेव गतिशीलायां पृथिव्याम् अवस्थितः मानवः पृथिवीं स्थिरामनुभवति। सूर्यादिग्रहाञ्च गतिशीलान् वेत्ति। 670-400 ख्रीस्ताब्दे आर्यभटः जन्म लब्धवानिति तेनैव विरचिते आर्यभटीयम् इत्यस्मिन् ग्रन्थे उल्लिखितम्। ग्रन्थोऽयं तेन 23तमे वयसि विरचितः। ऐतिहासिकस्रोतोभिः ज्ञायते यत् पाटलिपुत्रं निकषा आर्यभटस्य वेधशाला आसीत्। अनेन इदम् अनुमीयते यत् तस्य कर्मभूमिः पाटलिपुत्रमेव आसीत्। आर्यभटस्य योगदानं गणितज्योतिषा सम्बद्धं वर्तते, यत्र संख्यानाम् आकलनं महत्त्वम् आदधाति। आर्यभटः फलितज्योतिषशास्त्रे न विश्वसिति स्म। गाणितीयपद्धत्या कृतम् आकलनमाधृत्य एव तेन प्रतिपादितं यद् ग्रहणे राहुकेतुनामकौ दानवौ नास्ति कारणम्। तत्र तु सूर्यचन्द्रपृथिवी इति त्रीणि एव कारणानि। सूर्यं परितः भ्रमन्त्याः पृथिव्याः चन्द्रस्य परिक्रमापथेन संयोगाद् ग्रहणं भवति। यदा पृथिव्याः छायापातेन चन्द्रस्य प्रकाशः अवरुध्यते तदा चन्द्रग्रहणं भवति। तथैव पृथिवीसूर्ययोः मध्ये समागतस्य चन्द्रस्य छायापातेन सूर्यग्रहणं दृश्यते। समाजे नूतनानां विचाराणां स्वीकारे प्रायः सामान्यजनाः काठिन्यमनुभवन्ति। भारतीयज्योतिः शास्त्रे तथैव आर्यभटस्यापि विरोधः अभवत्।
तस्य सिद्धान्ताः उपेक्षिताः। स पण्डितं मन्यानाम् उपहासपात्रं जातः। पुनरपि तस्य दृष्टिः कालातिगामिनी दृष्टा। आधुनिकैः वैज्ञानिकैः तस्मिन् तस्य च सिद्धान्ते समादरः प्रकटितः। अस्मादेव कारणात् अस्माकं प्रथमोपग्रहस्य नाम आर्यभट इति कृतम्। वस्तुतः भारतीयायाः गणितपरम्परायाः अथ च विज्ञानपरम्परायाः असौ एकः शिखरपुरुषः आसीत्। मित्राणि, अधुना पाठस्य विवरणं कुर्मः। आदौ प्रथमं वाक्यं पश्यन्तु। पूर्वदिशायाम् उदेति सूर्यः पश्चिमदिशायां च अस्तं गच्छति इति दृश्यते हि लोके, परं न अनेन अवबोध्यमस्ति यत् सूर्यो गतिशीला इति। इदानीं शब्दार्थान् पश्यामः। पूर्वदिशायाम् इत्यत्र पूर्वदिशा इति आकारान्तस्त्रीलिङ्गशब्दः सप्तमी विभक्तिः एकवचनम् अस्ति। पूर्वदिशि इत्यर्थः। उदेति इत्यत्र उत् उपसर्गः इण् धातुः लट्लकारः प्रथमपुरुषः एकवचनम् अस्ति। उदयः भवति इत्यर्थः। सूर्यः इत्यत्र सूर्य इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। दिवाकरः इत्यर्थः। पश्चिमदिशायाम् इत्यत्र पश्चिमदिशा इति आकारान्तस्त्रीलिङ्गशब्दः सप्तमी विभक्तिः एकवचनम् अस्ति। पश्चिमदिशि इत्यर्थः। च इति अव्ययपदम् और इति हिन्द्यर्थं बोधयति। अस्तम् इत्यत्र अस्त इति अकारान्तपुल्लिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति, अर्थात् सूर्यः अदृश्यः भवति। गच्छति इति गम् धातोः लट्लकारस्य प्रथमपुरुषस्य एकवचनम् अस्ति। याति इत्यर्थः। दृश्यते इत्यत्र दृश् धातुः कर्मणि आत्मनेपदं लट्लकारः प्रथमपुरुषः एकवचनं वर्तते। अवलोक्यते इत्यर्थः। हि इति निश्चयार्थबोधकम् अव्ययपदम् अस्ति। एव इत्यर्थः। लोके इत्यत्र लोक इति अकारान्तपुल्लिङ्गशब्दः सप्तमी विभक्तिः एकवचनम् अस्ति। जगति इत्यर्थः। परम् इति अव्ययपदं किन्तु इत्यर्थं बोधयति। न इति निषेधार्थबोधकम् अव्ययपदं न हि इत्यर्थं बोधयति। अनेन इत्यत्र इदम् इति मकारान्तसर्वनामपुल्लिङ्गशब्दः तृतीया विभक्तिः एकवचनम् अस्ति, अर्थात् सूर्यस्य उदय अस्तक्रियाद्वारा। अवबोध्यम् इत्यत्र अवबोध्य इति अकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। ज्ञातव्यम् इत्यर्थः। यत् इति अव्ययपदम् अस्ति। कि इति हिन्द्यर्थः। सूर्यः इत्यत्र सूर्य इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। भानुः इत्यर्थः। गतिशीलः इत्यत्र गतिशील इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनं वर्तते। चलायमानः अथवा गतिमान् इत्यर्थः। अधुना प्रश्नोत्तराणां माध्यमेन भावम् अवगच्छामः। उदेति अर्थात् उदयः भवति। कः उदेति? सूर्यः उदेति। सूर्यः कस्यां दिशायाम् उदेति? सूर्यः पूर्वदिशायाम् उदेति। गच्छति अर्थात् याति। कः गच्छति? सूर्यः गच्छति। सूर्यः कुत्र गच्छति? सूर्यः अस्तं गच्छति। सूर्यः कस्यां दिशायाम् अस्तं गच्छति? सूर्यः
पश्चिमदिशायाम् अस्तं गच्छति। दृश्यते अर्थात् अवलोक्यते। कुत्र दृश्यते? लोके दृश्यते। लोके किं दृश्यते? सूर्यः पूर्वदिशायाम् उदेति पश्चिमदिशायां च अस्तं गच्छति इति लोके दृश्यते। अनेन किं न अवबोध्यम्? अनेन सूर्यः गतिशीलः इति न अवबोध्यम्। अधुना अग्रिमं वाक्यं पठामः। सूर्योचलः पृथिवी च चला या स्वकीये अक्षे घूर्णति इति साम्प्रतं सुस्थापितः सिद्धान्तः। अधुना अस्य वाक्यस्य शब्दार्थान् जानीमः। सूर्योचलः इत्यत्र सूर्यः अचलः इति विच्छेदः। सूर्यः स्थिरः इत्यर्थः। सूर्यः इत्यत्र सूर्य इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। भास्करः इत्यर्थः। सूर्यः इति विशेष्यपदं वर्तते। अचलः इत्यत्र अचल इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। स्थिरः इत्यर्थः। अचलः इति विशेषणपदम् अस्ति। पृथिवी इत्यत्र पृथिवी इति ईकारान्तस्त्रीलिङ्गशब्दः प्रथमा विभक्तिः एकवचनं वर्तते। भूमिः इत्यर्थः। पृथिवी इति विशेष्यपदम् अस्ति। चला इत्यत्र चला इति आकारान्तस्त्रीलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। अस्थिरा अथवा गतिशीला इत्यर्थः। एतद् विशेषणपदम् अस्ति। या इत्यत्र यद् इति दकारान्तसर्वनामशब्दः स्त्रीलिङ्गं प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् पृथिवी। स्वकीये इत्यत्र स्वकीय इति अकारान्तपुल्लिङ्गशब्दः सप्तमी विभक्तिः एकवचनं वर्तते, अर्थात् स्वस्मिन्। अक्षे इत्यत्र अक्ष इति अकारान्तपुल्लिङ्गशब्दः सप्तमी विभक्तिः एकवचनम् अस्ति। धुरी पर् इति हिन्द्याम्। घूर्णति इत्यत्र घूर्णधातुः लट्लकारः प्रथमपुरुषः एकवचनम् अस्ति। घूर्णनम् अथवा भ्रमणं करोति इत्यर्थः। साम्प्रतम् इति अव्ययपदम् अस्ति। अधुना इत्यर्थः। सुस्थापितः इत्यत्र सुस्थापित इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् प्रसिद्धः अथवा प्रतिष्ठितः। सिद्धान्तः इत्यत्र सिद्धान्त इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् निष्कर्षः। अधुना वाक्यानां भावम् अवगच्छामः। अचलः अर्थात् स्थिरः। कः अचलः अस्ति? सूर्यः अचलः अस्ति। सूर्यः कीदृशः वर्तते? सूर्यः अचलः वर्तते। चला अर्थात् अस्थिरः। का चला वर्तते? पृथिवी चला वर्तते। पृथिवी कीदृशी अस्ति? पृथिवी चला अस्ति। घूर्णति अर्थात् भ्रमणं करोति। का घूर्णति? पृथिवी घूर्णति। पृथिवी कुत्र घूर्णति? पृथिवी स्वकीये अक्षे घूर्णति। का स्वकीये अक्षे घूर्णति? पृथिवी स्वकीये अक्षे घूर्णति। पृथिवी स्वकीये अक्षे घूर्णति इति कः वर्तते? पृथिवी स्वकीये अक्षे घूर्णति इति सिद्धान्तः वर्तते। पृथिवी स्वकीये अक्षे घूर्णति इति कीदृशः सिद्धान्तः वर्तते? पृथिवी स्वकीये अक्षे घूर्णति इति सुस्थापितः सिद्धान्तः वर्तते। अधुना अग्रिमं वाक्यद्वयं पश्यामः। सिद्धान्तोऽयं प्राथम्येन येन प्रवर्तितः स आसीत् महान् गणितज्ञः
ज्योतिर्विच्च आर्यभटः। पृथिवी स्थिरा वर्तते इति परम्परया प्रचलिता रूढिः तेन प्रत्यादिष्टा। इदानीं शब्दार्थान् जानीमः। सिद्धान्तोऽयम् इत्यत्र सिद्धान्तः अयम् इति विच्छेदः। एषः सिद्धान्तः इत्यर्थः। अयम् इत्यत्र इदम् इति मकारान्तसर्वनामशब्दः पुल्लिङ्गे प्रथमा विभक्तिः एकवचनम् अस्ति। एषः इत्यर्थः। एतत् पदं सिद्धान्तः इति पदस्य विशेषणम् अस्ति। सिद्धान्तः इति च विशेष्यपदं वर्तते। प्राथम्येन इत्यत्र प्राथम्य इति अकारान्तनपुंसकलिङ्गशब्दः तृतीया विभक्तिः एकवचनम् अस्ति, अर्थात् सर्वप्रथमम्। येन इत्यत्र यद् इति दकारान्तसर्वनामपुल्लिङ्गशब्दः तृतीया विभक्तिः एकवचनं वर्तते। आर्यभटेन इत्यर्थः। प्रवर्तितः इत्यत्र प्र उपसर्गः वृतधातुः क्त प्रत्ययः प्रवर्तित इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् निर्मितः अथवा अन्विष्टः। सः इत्यत्र तद् इति दकारान्तसर्वनामशब्दः पुल्लिङ्गे प्रथमा विभक्तिः एकवचनं वर्तते। वः इति हिन्द्यर्थः। आसीत् इत्यत्र अस् धातुः लङ्लकारः प्रथमपुरुषः एकवचनम् अस्ति, अर्थात् अवर्तत। महान् इत्यत्र महत् इति तकारान्तशब्दः पुल्लिङ्गं प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् प्रमुखः अथवा महत्त्वपूर्णः। महान् इति पदं गणितज्ञः इति पदस्य विशेषणम् अस्ति। गणितज्ञः इति च विशेष्यपदं वर्तते। गणितज्ञः इत्यत्र गणितज्ञ इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। यः गणितं जानाति सः गणितज्ञः। ज्योतिर्विच्च अत्र ज्योतिः विद् च इति विच्छेदः वर्तते, अर्थात् यः ज्योतिषं जानाति सः ज्योतिर्विद्। आर्यभटः इत्यत्र आर्यभट इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। आर्यभटः इति एतत् संज्ञापदं वर्तते। स्थिरा इत्यत्र स्थिरा इति आकारान्तस्त्रीलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। अचला इत्यर्थः। वर्तते इत्यत्र वृतधातुः लट्लकारस्य प्रथमपुरुषः एकवचनं वर्तते। अस्ति इत्यर्थः। प्रचलिता इत्यत्र प्र उपसर्गः चल् धातुः क्त प्रत्ययः प्रचलिता इति आकारान्तस्त्रीलिङ्गशब्दः प्रथमा विभक्तिः एकवचनं वर्तते, अर्थात् प्रसिद्धा। तेन इत्यत्र तद् इति दकारान्तसर्वनामशब्दः पुल्लिङ्गं तृतीया विभक्तिः एकवचनम् अस्ति, अर्थात् आर्यभटेन। प्रत्यादिष्टा इत्यत्र प्रति आङ् उपसर्गौ दिश् धातुः क्त प्रत्ययः प्रत्यादिष्टा इति आकारान्तस्त्रीलिङ्गशब्दः प्रथमा विभक्तिः एकवचनं च वर्तते। खण्डिता इत्यर्थः। अधुना प्रश्नोत्तराणां माध्यमेन भावं जानीमः। प्रवर्तितः अर्थात् निर्मितः अथवा अन्विष्टः। कः प्रवर्तितः? अयं सिद्धान्तः प्रवर्तितः। अयं सिद्धान्तः केन प्रवर्तितः? अयं सिद्धान्तः आर्यभटेन प्रवर्तितः। सिद्धान्तोऽयं कथं प्रवर्तितः? सिद्धान्तोऽयं प्राथम्येन प्रवर्तितः। कः सिद्धान्तः प्राथम्येन प्रवर्तितः? सूर्योच्चलः पृथिवी च चला या स्वकीये अक्षे घूर्णति इति सिद्धान्तः प्राथम्येन प्रवर्तितः। सूर्योच्चलः पृथिवी च चला या स्वकीये अक्षे घूर्णति इति अयं सिद्धान्तः केन प्राथम्येन प्रवर्तितः? सूर्योच्चलः
पृथिवी च चला या स्वकीये अक्षे घूर्णति इति अयं सिद्धान्तः आर्यभटेन प्राथम्येन प्रवर्तितः। आर्यभटः कः आसीत्? आर्यभटः महान् गणितज्ञः ज्योतिर्विच्च आसीत्। प्रत्यादिष्टा अर्थात् खण्डिता। का प्रत्यादिष्टा? रूढिः प्रत्यादिष्टा। रूढिः केन प्रत्यादिष्टा? रूढिः तेन प्रत्यादिष्टा। वाक्ये तेन इति पदं कस्मै प्रयुक्तम्? वाक्ये तेन इति पदम् आर्यभटाय प्रयुक्तम्। आर्यभटेन का रूढिः प्रत्यादिष्टा? पृथिवी स्थिरा वर्तते इति रूढिः आर्यभटेन प्रत्यादिष्टा। पृथिवी स्थिरा वर्तते इति कीदृशी रूढिः आर्यभटेन प्रत्यादिष्टा? पृथिवी स्थिरा वर्तते इति परम्परया प्रचलिता रूढिः आर्यभटेन प्रत्यादिष्टा। अधुना अग्रिमं वाक्यद्वयं पश्यन्तु। तेन उदाहृतं यद्गतिशीलायां नौकायाम् उपविष्टः मानवः नौकां स्थिराम् अनुभवति, अन्याञ्च पदार्थान् गतिशीलान् अवगच्छति। अधुना शब्दार्थान् जानीमः। तेन इत्यत्र तद् इति दकारान्तसर्वनामशब्दः पुल्लिङ्गं, तृतीया विभक्तिः, एकवचनम् अस्ति, अर्थात् आर्यभटेन। उदाहृतम् इत्यत्र उत् आङ् उपसर्गौ हृ धातुः क्त प्रत्ययः, उदाहृत इति अकारान्तनपुंसकलिङ्गशब्दः, प्रथमा विभक्तिः, एकवचनं च वर्तते। उदाहरणं प्रदत्तम् इत्यर्थः। नौकायाम् इत्यत्र नौका इति आकारान्तस्त्रीलिङ्गशब्दः, सप्तमी विभक्तिः, एकवचनम् अस्ति, तरण्याम् इत्यर्थः। गतिशीलायाम् इत्यत्र गतिशीला इति आकारान्तस्त्रीलिङ्गशब्दः, सप्तमी विभक्तिः, एकवचनम् अस्ति, चलायमानायाम् इत्यर्थः। गतिशीलायाम् इति पदं नौकायाम् इति पदस्य विशेषणम् अस्ति। नौकायाम् इति च विशेष्यं वर्तते। उपविष्टः इत्यत्र उप उपसर्गः विश् धातुः क्त प्रत्ययः, उपविष्ट इति अकारान्तपुल्लिङ्गशब्दः, प्रथमा विभक्तिः, एकवचनं च वर्तते, अर्थात् आसीनः। उपविष्टः इति मानवः इत्यस्य विशेषणम् अस्ति। मानवः इति च विशेष्यं वर्तते। मानवः इत्यत्र मानव इति अकारान्तपुल्लिङ्गशब्दः, प्रथमा विभक्तिः, एकवचनं च अस्ति, मनुष्यः इत्यर्थः। नौकाम् इत्यत्र नौका इति आकारान्तस्त्रीलिङ्गशब्दः, द्वितीया विभक्तिः, एकवचनम् अस्ति, तरणीम् इत्यर्थः। स्थिराम् इत्यत्र स्थिरा इति आकारान्तस्त्रीलिङ्गशब्दः, द्वितीया विभक्तिः, एकवचनम् अस्ति, अचलाम् इत्यर्थः। स्थिराम् इति पदं नौकाम् इति पदस्य विशेषणम् अस्ति। नौकाम् इति च विशेष्यपदं वर्तते। अनुभवति इत्यत्र अनु उपसर्गः भूधातुः, लट्लकारः प्रथमपुरुषः, एकवचनं च अस्ति, अनुभवं करोति इत्यर्थः। अन्यान् इत्यत्र अन्य इति अकारान्तसर्वनामशब्दः, पुल्लिङ्गे द्वितीया विभक्तिः, बहुवचनम् अस्ति, अपरान् इत्यर्थः। पदार्थान् इत्यत्र पदार्थ इति अकारान्तपुल्लिङ्गशब्दः, द्वितीया विभक्तिः, बहुवचनम् अस्ति, अर्थात् वस्तूनि। अवगच्छति इत्यत्र अव उपसर्गः गम् धातोः लट्लकारः, प्रथमपुरुषस्य एकवचनं वर्तते, अर्थात् जानाति। अधुना प्रश्नोत्तराणां माध्यमेन
भावम् अवगच्छामः। अनुभवति अर्थात् अनुभवं करोति। कः अनुभवति? मानवः अनुभवति। कीदृशः मानवः अनुभवति? उपविष्टः मानवः अनुभवति। कुत्र उपविष्टः मानवः अनुभवति? नौकायाम् उपविष्टः मानवः अनुभवति। कीदृश्यां नौकायाम् उपविष्टः मानवः अनुभवति? गतिशीलायां नौकायाम् उपविष्टः मानवः अनुभवति। गतिशीलायां नौकायाम् उपविष्टः मानवः किम् अनुभवति? गतिशीलायां नौकायाम् उपविष्टः मानवः नौकां स्थिराम् अनुभवति। अवगच्छति अर्थात् जानाति। कः अवगच्छति? मानवः अवगच्छति। मानवः कान् अवगच्छति? मानवः पदार्थान् अवगच्छति। मानवः कान् पदार्थान् अवगच्छति? मानवः अन्यान् पदार्थान् अवगच्छति। मानवः अन्यान् पदार्थान् कीदृशान् अवगच्छति? मानवः अन्यान् पदार्थान् गतिशीलान् अवगच्छति। अधुना अग्रिमं वाक्यं पश्यामः। एवमेव गतिशीलायां पृथिव्याम् अवस्थितः मानवः पृथिवीं स्थिराम् अनुभवति। सूर्यादिग्रहान् च गतिशीलान् वेत्ति। अधुना शब्दार्थान् जानीमः। एवमेव अत्र एवम् एव इति पदविभागः अस्ति। द्वयमपि अव्ययपदम्। तथैव इत्यर्थः। गतिशीलायाम् इत्यत्र गतिशीला इति आकारान्तस्त्रीलिङ्गशब्दः सप्तमी विभक्तिः एकवचनम् अस्ति। चलायमानायाम् अथवा गतियुक्तायाम् इत्यर्थः। पृथिव्याम् इत्यत्र पृथिवी इति ईकारान्तस्त्रीलिङ्गशब्दः सप्तमी विभक्तिः एकवचनम् अस्ति। भूमौ इत्यर्थः। अवस्थितः इत्यत्र अव उपसर्गः स्थाधातोः क्तप्रत्ययः अवस्थित इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। स्थितः इत्यर्थः। अवस्थितः इति पदं मानवः इति पदस्य विशेषणम् अस्ति। मानवः इति च विशेष्यपदं वर्तते। पृथिवीम् इत्यत्र पृथिवी इति ईकारान्तस्त्रीलिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति। धराम् इत्यर्थः। स्थिराम् इत्यत्र स्थिरा इति आकारान्तस्त्रीलिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति। अचलाम् इत्यर्थः। अनुभवति इत्यत्र अनु उपसर्गः भूधातुः लट्लकारः प्रथमपुरुषस्य एकवचनम् अस्ति। अनुभवं करोति इत्यर्थः। सूर्यादिग्रहान् इत्यत्र सूर्यादिग्रह इति अकारान्तपुल्लिङ्गशब्दः द्वितीया विभक्तिः बहुवचनम् अस्ति। अर्थात् सूर्यः इत्यादयः नवग्रहान्। च इति अव्ययपदम् अस्ति। और इति हिन्द्यर्थः। गतिशीलान् इत्यत्र गतिशील इति अकारान्तपुल्लिङ्गशब्दः द्वितीया विभक्तिः बहुवचनम् अस्ति। अर्थात् गतिमानान्। वेत्ति इत्यत्र विदधातुः लट्लकारः प्रथमपुरुषः एकवचनम् अस्ति। जानाति इत्यर्थः। अधुना प्रश्नोत्तराणां माध्यमेन भावम् अवगच्छामः। अनुभवति अर्थात् अनुभवं करोति। कः अनुभवति? मानवः अनुभवति। कीदृशः मानवः अनुभवति? अवस्थितः मानवः अनुभवति। कुत्र अवस्थितः मानवः अनुभवति? पृथिव्याम् अवस्थितः मानवः अनुभवति। कीदृश्यां पृथिव्याम् अवस्थितः मानवः अनुभवति? गतिशीलायां पृथिव्याम् अवस्थितः मानवः अनुभवति। गतिशीलायां पृथिव्याम् अवस्थितः मानवः किम् अनुभवति? गतिशीलायां पृथिव्याम् अवस्थितः मानवः पृथिवीं स्थिराम् अनुभवति। वेत्ति अर्थात् जानाति। कः वेत्ति? मानवः वेत्ति।
मानवः कान् वेत्ति? मानवः सूर्यादिग्रहान् वेत्ति। मानवः कीदृशान् सूर्यादिग्रहान् वेत्ति? मानवः गतिशीलान् सूर्यादिग्रहान् वेत्ति। अधुना अग्रिमं वाक्यं पश्यामः। 670–400 ख्रीस्ताब्दे आर्यभटः जन्म लब्धवानिति तेनैव विरचिते आर्यभटीयम् इत्यस्मिन् ग्रन्थे उल्लिखितम्। ग्रन्थोऽयं तेन 23तमे वयसि विरचितः। इदानीं शब्दार्थान् जानीमः। ख्रीस्ताब्दे इत्यत्र ख्रीस्ताब्द इति अकारान्तपुंलिङ्गशब्दः, सप्तमी विभक्तिः, एकवचनम् अस्ति। वर्षे इत्यर्थः। 670–400 वर्षे अर्थात् 476वें वर्ष में इति हिन्द्यर्थः। आर्यभटः इत्यत्र आर्यभट इति अकारान्तपुंलिङ्गशब्दः, प्रथमा विभक्तिः, एकवचनं वर्तते। आर्यभटः इति संज्ञापदं वर्तते। लब्धवान् इति अत्र लब्धवान् इति एवं पदविभागः अस्ति। लब्धवान् इत्यत्र लभ् धातुः, क्तवतु प्रत्ययः, लब्धवत् इति तकारान्तपुंलिङ्गशब्दः, प्रथमा विभक्तिः, एकवचनम् अस्ति। प्राप्तवान् इत्यर्थः। तेनैव अत्र तेन एव इति विच्छेदः, अर्थात् आर्यभटेन एव। तेन इत्यत्र तद् इति दकारान्तसर्वनामशब्दः पुल्लिङ्गे तृतीया विभक्तिः, एकवचनम् अस्ति, अर्थात् आर्यभटेन एव इति निश्चयार्थबोधकम् अव्ययपदं वर्तते। हि इत्यर्थः। विरचिते इत्यत्र वि उपसर्गः, रच् धातुः, क्त प्रत्ययः, विरचित इति अकारान्तपुंलिङ्गशब्दः, सप्तमी विभक्तिः, एकवचनं वर्तते, अर्थात् लिखिते। आर्यभटीयम् इत्यत्र आर्यभटीय इति अकारान्तपुंलिङ्गशब्दः, प्रथमा विभक्तिः, एकवचनम् अस्ति। आर्यभटीयम् इति ग्रन्थस्य नाम अस्ति। इत्यस्मिन् इत्यत्र इति अस्मिन् इति विच्छेदः, अर्थात् आर्यभटीयं नामके ग्रन्थे। ग्रन्थे इत्यत्र ग्रन्थ इति अकारान्तपुंलिङ्गशब्दः, सप्तमी विभक्तिः, एकवचनं वर्तते। पुस्तके इत्यर्थः। उल्लिखितम् इत्यत्र उत् उपसर्गः, लिख् धातुः, क्त प्रत्ययः, उल्लिखित इति अकारान्तनपुंसकलिङ्गं, प्रथमा विभक्तिः, एकवचनम् अस्ति। लिखितम् इत्यर्थः। ग्रन्थोऽयम् अत्र ग्रन्थः अयम् इति विच्छेदः, अर्थात् आर्यभटीयम् इति ग्रन्थः। ग्रन्थः इत्यत्र ग्रन्थ इति अकारान्तपुंलिङ्गशब्दः, प्रथमा विभक्तिः, एकवचनम् अस्ति, अर्थात् पुस्तकम्। अयम् इत्यत्र इदम् इति मकारान्तसर्वनामशब्दः, पुल्लिङ्गं, प्रथमा विभक्तिः, एकवचनम् अस्ति। एषः इत्यर्थः। तेन इत्यत्र तद् इति दकारान्तसर्वनामपुल्लिङ्गशब्दः, तृतीया विभक्तिः, एकवचनम् अस्ति, अर्थात् आर्यभटेन। त्रयोविंशतितमे इत्यत्र त्रयोविंशतितम इति अकारान्तपुंलिङ्गशब्दः, सप्तमी विभक्तिः, एकवचनम् अस्ति, अर्थात् तेयिसवे इति हिन्द्यर्थः। वयसि इत्यत्र वयस् इति सकारान्तनपुंसकलिङ्गशब्दः, सप्तमी विभक्तिः, एकवचनम् अस्ति, अर्थात् अवस्थायाम्। विरचितः इत्यत्र विरचित इति अकारान्तपुंलिङ्गशब्दः, प्रथमा विभक्तिः, एकवचनम् अस्ति, अर्थात् लिखितः। अधुना भावार्थं जानीमः। लब्धवान् अर्थात् प्राप्तवान्। कः लब्धवान्? आर्यभटः लब्धवान्। आर्यभटः किं लब्धवान्? आर्यभटः जन्म लब्धवान्। आर्यभटः कदा जन्म लब्धवान्? आर्यभटः 670–400 ख्रीस्ताब्दे जन्म लब्धवान्।
आर्यभटः 670–400 ख्रीस्ताब्दे जन्म लब्धवानिति कुत्र उल्लिखितम् अस्ति? 670–400 ख्रीस्ताब्दे आर्यभटः जन्म लब्धवानिति तेनैव विरचिते आर्यभटीयम् इत्यस्मिन् ग्रन्थे उल्लिखितम्। विरचितः अर्थात् लिखितः अथवा निर्मितः। कः विरचितः? ग्रन्थः विरचितः। ग्रन्थः केन विरचितः? ग्रन्थः आर्यभटेन विरचितः। आर्यभटेन कस्मिन् वयसि ग्रन्थः विरचितः? आर्यभटेन 23तमे वयसि ग्रन्थः विरचितः। आर्यभटेन विरचितस्य ग्रन्थस्य नाम किम् आसीत्? आर्यभटेन विरचितस्य ग्रन्थस्य नाम आर्यभटीयम् इति आसीत्। इदानीम् अग्रिमं वाक्यं पश्यन्तु। ऐतिहासिकस्रोतोभिः ज्ञायते यत् पाटलिपुत्रं निकषा आर्यभटस्य वेधशाला आसीत्। अनेन इदम् अनुमीयते यत् तस्य कर्मभूमिः पाटलिपुत्रमेव आसीत्। अधुना शब्दार्थान् जानीमः। ऐतिहासिकस्रोतोभिः इत्यत्र ऐतिहासिकस्रोतस् इति सकारान्तनपुंसकलिङ्गशब्दः। तृतीया विभक्तिः बहुवचनम् अस्ति, अर्थात् ऐतिहासिकसूत्रद्वारा। ज्ञायते इत्यत्र ज्ञाधातुः भाववाच्ये आत्मनेपदं प्रथमपुरुषस्य एकवचनं वर्तते, अर्थात् ज्ञातं भवति। यत् इति अव्ययपदम् अस्ति। कि इति हिन्द्यर्थः। पाटलिपुत्रम् इत्यत्र पाटलिपुत्र इति अकारान्तपुल्लिङ्गशब्दः। द्वितीया विभक्तिः एकवचनम् अस्ति। पाटलिपुत्रम् इति नगरस्य नाम। निकषा इति अव्ययपदम् अस्ति, अर्थात् समीपे। निकषा इति अस्य योगे द्वितीया विभक्तिः प्रयुज्यते, अतः पाटलिपुत्रम् इत्यत्र द्वितीया विभक्तिः अस्ति। आर्यभटस्य इत्यत्र आर्यभट इति अकारान्तपुल्लिङ्गशब्दः। षष्ठी विभक्तिः एकवचनम् अस्ति, अर्थात् आर्यभटः नाम्नः ज्योतिषज्ञस्य। वेधशाला इत्यत्र वेधशाला इति आकारान्तस्त्रीलिङ्गशब्दः। प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् ग्रहनक्षत्रतारकादीनाम् अध्ययनकेन्द्रम्। आसीत् इत्यत्र अस् धातुः लङ्लकारः प्रथमपुरुषः एकवचनम् अस्ति, अर्थात् अभवत्। अनेन इत्यत्र इदम् इति मकारान्तसर्वनामशब्दः। पुल्लिङ्गं तृतीया विभक्तिः एकवचनम् अस्ति, अर्थात् ऐतिहासिकस्रोतसां माध्यमेन। इदम् इत्यत्र इदम् इति मकारान्तसर्वनामशब्दः नपुंसकलिङ्गं प्रथमा विभक्तिः एकवचनम् अस्ति। एतत् इत्यर्थः। अनुमीयते इत्यत्र अनु उपसर्गः मा धातुः कर्मणि लट्लकारः प्रथमपुरुषस्य एकवचनम् अस्ति। अनुमानं क्रियते इत्यर्थः। तस्य इत्यत्र तद् इति दकारान्तसर्वनामशब्दः। पुल्लिङ्गं षष्ठी विभक्तिः एकवचनम् अस्ति, अर्थात् आर्यभटस्य। कर्मभूमिः इत्यत्र कर्मभूमि इति इकारान्तस्त्रीलिङ्गशब्दः। प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् कार्यस्थानम्। पाटलिपुत्रमेव अत्र पाटलिपुत्रम् एव इति पदविभागः अस्ति। एव इति निश्चयार्थबोधकम् अव्ययपदम् अस्ति। हि इत्यर्थः। अधुना प्रश्नोत्तराणां माध्यमेन वाक्यस्य भावम् अवगच्छामः। आसीत् अर्थात् भवति स्म। का आसीत्? वेधशाला आसीत्। कस्य वेधशाला आसीत्? आर्यभटस्य वेधशाला आसीत्। आर्यभटस्य वेधशाला कुत्र आसीत्? आर्यभटस्य वेधशाला पाटलिपुत्रं निकषा आसीत्। आर्यभटस्य वेधशाला पाटलिपुत्रं निकषा आसीत् इति केन ज्ञायते?
आर्यभटस्य वेधशाला पाटलिपुत्रं निकषा आसीत् इति ऐतिहासिकस्रोतोभिः ज्ञायते। ऐतिहासिकस्रोतोभिः किं ज्ञायते? ऐतिहासिकस्रोतोभिः ज्ञायते यत् पाटलिपुत्रमेव आर्यभटस्य कर्मभूमिः आसीत्। मित्राणि, एतावता अस्माभिः 14 पाठस्य प्रथमः भागः पठितः। भारतीयगणितशास्त्रे ज्योतिषशास्त्रे च आर्यभटस्य किं योगदानम् आसीत् इति पाठस्य अग्रिमे भागे पठिष्यामः। धन्यवादः।